नमः। हरिः ॐ। ऋतमेव परमेष्ठी ऋतन्नात्येति किञ्चन ऋते समुद्र आहितः ऋते भूमिधियग्विश्रिता अग्निस्तिग्मेन शोचिषा तप आक्रान्तमुष्णिहा शिरस्तपस्याहितम् वैश्वानरस्य तेजसा ऋतेनाहास्य निवर्तये सत्येन परिवर्तये तपसास्यानुवर्तये श्रेणास्योपवर्तये शग्मेनाहास्याभिवर्तये तदृतं तत्सत्यम् तद्व्रतं तच्छकेयम् तेन शकेयन्तेन राध्यासम् यद्धर्मः पर्यवर्तयत् अन्तान् पृथिव्या दिवः अग्निरीशानवोजसा वरुणोऽधीतिभिः सह इन्द्रो मरुद्भिः सखिभिः सह अग्निस्तिग्मेन शोचिषा तप आक्रान्तमुष्णिहा शिरस्तपस्याहितम् वैश्वानरस्य तेजसा ऋतेनाहास्य निवर्तये सत्येन परिवर्तये तपसास्यानुवर्तये शिवेनास्योपवर्तये शग्मेनाहास्याभिवर्तये तदृतं तत्सत्यम् तद्व्रतं तच्छकेयम् तेन शकेयन्तेन राध्यासम् यो अस्याः पृथिव्यास्त्वचि निवर्तयत्योषधीः अग्निरीशानवोजसा वरुणोऽधीतिभिः सह इन्द्रो मरुद्भिः सखिभिः सह अग्निस्तिग्मेन शोचिषा तप आक्रान्तमुष्णिहा शिरस्तपस्याहितम् वैश्वानरस्य तेजसा ऋतेनाहास्य निवर्तये सत्येन परिवर्तये तपसास्यानुवर्तये शिवेनास्योपवर्तये शग्मेनास्याभिवर्तये तदृतं तत्सत्यम् तद्व्रतं तच्छकेयम् तेन शकेयन्तेन राध्यासम् एकं मासमुदसृजते परमेष्ठी प्रजाभ्यः तेनाभ्यो मह आवहत् अमृतं मर्त्याभ्यः प्रजामनुप्रजायसे तदुते मर्त्यामृतम् येन मासा अर्धमासाः ऋतवः परिवत्सराः येन ते प्रजापते ईजानस्यन्यवर्तयन् तेनाहमस्य ब्रह्मणा निवर्तयामि जीवसे अग्निस्तिग्मेन शोचिषा तप आक्रान्तमुष्णिहा शिरस्तपस्याहितम् वैश्वानरस्य तेजसा ऋतेनाहास्य निवर्तये सत्येन परिवर्तये तपसा
शिवेनास्यानुवर्तये शिवेनास्योपवर्तये शग्मेनास्याभिवर्तये तदृदं तत्सत्यम् तद्व्रतं तच्छकेयम् तेन शकेयम् तेन राध्यासम् देवा वै यज्ञे कुर्वत तदसुरा अकुर्वत ते सुरा ऊर्ध्वम् पृष्ठेभ्यो नापश्यन् ते केशानग्रे वपन्त अथ श्मश्रूणि अथोपपक्षौ ततस्ते वाहाञ्जायन् पराभवन् यस्यैवं वपन्ति अवामेरि अथोपरैव भवति अथ एवा ऊर्ध्वं पृष्ठेभ्यो पश्यन् तौ पपक्षावग्रे वपन्त अथ श्मश्रूणि अथ केशान् ततस्ते भवन् सुवर्गं लोकमायन् यस्यैवं वपन्ति भवत्यात्मना अथा सुवर्गं लोकमेति अथैतन्मनुर्वप्त्रे मिथुनमपश्यत् श्मश्रूण्यग्रे वपत अथोपपक्षौ अथ केशान् ततो वै सप्राजायत प्रजया पशुभिः यस्यैवं वपन्ति प्रजया पशुभिर्मिथुनैर्जायते देवासुराः संयत्तासन् ते संवत्सरे व्यायच्छन्त तान् देवाश्चातुर्मास्यैरेवाभिप्रायुञ्जत वैश्वदेवेन चतुरो मासो वृञ्जतेन्द्रराजानः तान् शीर्षन्निचावर्तयन्त परिच वरुणप्रभासैश्चतुरो मासो वृञ्जत वरुणराजानः तान् शीर्षन्निचावर्तयन्त परिच सागमेधैश्चतुरो मासो वृञ्जत सोमराजानः तान् शीर्षन्निचावर्तयन्त परिच या संवत्सर उपजीवासीवे तामेषामुरुञ्जत ततो देवा अभवन् परासुराः यदेवं विद्वांश्चातुर्मास्यैर्यजते भ्रातव्यस्यैव मासो भृत्वा शीर्षन्निच वर्तयते परिच यैषा संवत्सर उपजीवा वृन्देतां भ्रातृव्यस्य क्षुधास्य भ्रातृव्यः परा भवति लोहितायसेन निवर्तयते यद्वा इमामग्निर्हृता वागते निवर्तयति एतदेवैनागो रूपं कृत्वा निवर्तयति सादश्वश्वो भूयसी भवन्त्येति प्रजायते यदेवं विद्वान् लोहितायसेन निवर्तयते एतदेव रूपं कृत्वा निवर्तयते सततश्वश्वो भूयान् भवन्नेति प्रैव जायते त्रेण्याशकल्या निवर्तयेत त्रीणि वै देवानामृद्धानि त्रीणि छन्दागुंसि त्रीणि सवनानि त्रय इमे लोकाः ऋद्ध्यामेव तद्वीर्यजेषु लोकेषु प्रतिष्ठति यच्चातुर्मास्य याज्याः मनो नामद्ये देवे
पुनश्चेत चतुर्षु मासेषु निवर्तयेत परोक्षमेव तद्देवेभ्य आत्मनो वद्यत्यनाग्रस्काय देवानां वा एष आनीतः यश्चातुर्मास्य याजी य एवं विद्वान् च वर्तयते परिच देवता एवाप्येति नास्य रुद्रः प्रजां पशूनभिमन्यते आयुषः प्राणगुं सन्तनो प्राणादपानगुं सन्तनो अपानाद्व्यानगुं सन्तनो व्यानाच्चक्षुः सन्तनो चक्षुषश्रोत्रगुं सन्तनो श्रोत्रान्मनः सन्तनो मनसो वाचगुं सन्तनो वाच आत्मानगुं सन्तनो आत्मनः पृथिवीगुं सन्तनो पृथिव्या अन्तरिक्षगुं सन्तनो अन्तरिक्षाद्दिवगुं सन्तनो दिवः सुवः सन्तनो इन्द्रो दधीच अस्थभिः वृत्राण्यप्रतिष्कुतः यथारणवतीर्नव इच्छन्नश्वस्य यच्छिरः पर्वतेष्वपश्रितम् तद्विदच्छर्यणावती अत्राह घोरमन्मद नामत्पष्टुरपीच्यम् इत्था चन्द्रमसो गृहे इन्द्रमिद्गाथिनो बृहद् इन्द्रमर्केभिरर्किणः इन्द्रम् वाणीरनूषत इन्द्रयुद्धर्योः स चाः सम्मिश्र आवचो युजा इन्द्रो वज्रीहिरण्ययः इन्द्रो दीर्घाय चक्षसे आसूर्यगुं रोहयद्दिवि दिगोभिरद्रिमैरयत् इन्द्रवाजेषु नो अव सहस्रप्रधनेषु च उग्र उग्राभिरूतिभिः तमिन्द्रम् वाजयामसि महे वृत्राय हन्तवे समृषा वृषभो भुवत् इन्द्रः सदा मने कृतः ओजिष्ठः सबले हितः द्युम्नी श्लोके स सौम्यः गिरावज्रो न संहृतः सबलो अणपच्युतः ववक्षुरुद्रो अस्त्रतः देवासुराः संयत्ता आसन् स प्रजापतिरिन्द्रम् ज्येष्ठम् पुत्रमपन्यधत्त नेदेन वसुरावलीयागुंसो हनन्निति प्रह्रादो हवैकायाधवः विरोचनग्रस्वम् पुत्रमपन्यधत्त नेदेनम् देवा अहनन्निति ते देवाः प्रजापतिमुपसमेत्योषुः नाराजगस्य युद्धमस्ति इन्द्रमन्विच्छामेति तञ्यज्ञक्रतुभिरन्वैच्छन् तञ्यज्ञक्रतुभिर्नान्वविन्दन् तमिष्टिभिरन्वैच्छन् तमिष्टिभिरन्वविन्दन् तदिष्टीनामिष्टित्वम् ज्येष्ठयो हवै नाम तायिष्ठयदित्याचक्षते परोक्षेण परोक्षप्रियायिभिदेवाः तस्मादेतमाज्ञा वैष्णवमेकादशकपालम् दीक्षणीयन्निरवपन् तदपद्रुत्यादन्वत तान् पत्नी संयाजान् औपानयन् ते तदन्तमेव कृत्वोदद्रवन् ते प्रायणीयमभिसमारोहन् तदपद्रुत्यादन्वत तान् चैकन्त उपानयन् ते तदन्तमेव कृत्वोदद्रवन् तातिथ्यमभिसमारोहन् तदपद्रुत्यादन्वत तानिडाहान्त उपानयन् ते तदन्तमेव कृत्वोदद्रवन् तस्मादेता एतदन्ता इष्टयः सन्तिष्ठन्ते
एवं हि देवा अकुर्वत इति देवा अकुर्वत इत्युवै मनुष्याः कुर्वते ते देवा ऊचुः यद्वादितमुच्चैर्यज्ञेन चराम तन्नोऽसुराः पाप्मानुविन्दन्ति उपागुंषोपसदा चराम तथा नोऽसुराः पाप्मानानुवेत्स्यन्तीति तौ पागुंषोपसदमसन्वद तिस्र एव सामिधेनीरणोच्य सुरेणाघारमाघार्य तिस्रः पराचीराहुतीर्हुत्वा श्रुवेणोपसदञ्जुहवाञ्चक्रुः उग्रम् वचो अपावधीम् त्वेषम् वचो अपावधीतिस्वाहेति अशनया पिपासे हवा उग्रम् वचः येनश्च वैरहत्यम् च त्वेषम् वचः एतम् हवावदच्चतुर्धा विहितम् पाप्मानम् देवा अपजघ्निरे ततो एवैतदेवम् विद्यजमानः तिस्र एव सामिधेनीरणोच्य श्रुवेणाघारमाघार्य तिस्रः पराचीराहुतीर्हुत्वा श्रुवेणोपसदञ्जुहोति उग्रम् वचो अपावधीम् त्वेषम् वचो अपावधीतिस्वाहेति अशनया पिपासे हवा उग्रम् वचः येनश्च वैरहत्यम् च त्वेषम् वचः एतमेव तच्चतुर्धा विहितम् पाप्मानम् यजमानोपहते तेभिनीयैवाः पशुमालभन्त अह्न एव तद्देवा अवर्तिम् पाप्मानम् मृत्युमपजघ्निरे तेनाभिनीये रात्रे प्राचरन् रात्रिया एव तद्देवा अवर्तिम् पाप्मानम् मृत्युमपजघ्निरे तस्मादभिनीयैवाः पशुमालभेद अह्न एव तद्यजमानो वर्तिम् पाप्मानम् भ्रातृव्यानपनुदते तेनाभिनीये रात्रे प्रचरेत् रात्रिया एव तद्यजमानो वर्तिम् पाप्मानम् भ्रातृव्यानपनुदते स एष उपवसति ये हन्ति देवत्यः पशुरालभ्यते द्वयम् वा अस्मिन् लोके यजमानः अस्ति च मागुंसम् च अस्ति चैव तेन मागुंसम् च यजमानः सग्रस्कुरुते तावा एताः पञ्च देवताः अग्निशोमावग्निर्मित्रा वरुणौ पञ्चपञ्ची वै यजमानः त्वम् मागुंसग्स्नाभास्थिमज्जा एतमेव तत्पञ्चधा विहितमात्मानम् वरुणपाशान्मुञ्चति भेषजतायै निर्वरुणत्वाय तगु सप्तभिश्छन्दोभिः प्रातरः क्वयन् तस्माः सप्तादराणि छन्दागुंसि प्रातरनुभागेनोच्यन्ते तमेतयोपसमेत्योपासीदन् उपास्मै जायतानर इति तस्मादेतया बहिष्पवमान उपसद्यः स समुद्र उत्तरतः प्राज्वलद्धूम्यन्तेन एष वावस समुद्रः यच्चात्वालः एष उवेव स भूम्यन्तः यद्वेहेध्यन्तः तदेतत्त्रिशलम् त्रिपूरुषम् तस्मात् तन्त्रिविदस्तम् खनन्ति स सुवर्णरजताभ्याः कुशीभ्याम् परिगृहीतासीत् तय्यदस्या अध्यजनयन् तस्मादादित्यः अथ यत्सुवर्णरजताभ्याः कुशीभ्याम् परिगृहीत आसीत् सास्य कौशिकताः तन्त्रिवृताभिप्रास्तुवत तन्त्रिवृता ददद तन्त्रिवृता हरन्
यावती त्रिवृतो मात्राः तम् पञ्चदशेनाभिप्रास्तुवत तम् पञ्चदशेनाददत तम् पञ्चदशेनाहरन् यावती पञ्चदशस्य मात्राः तगु सप्तदशेनाभिप्रास्तुवत तगु सप्तदशेनाददत तगु सप्तदशेनाहरन् यावती सप्तदशस्य मात्राः सप्तदशेन ह्रियमाणस्य तेजोहरो वदते तमेकविपुंसेनाभिप्रास्तुवत तमेकविपुंसेनाददत तमेकविपुंसेनाहरन् यावत्येकविपुंसस्य मात्राः ते यत्रिवृताः स्तुवते त्रिवृतैव तद्यजमानमाददते तम् त्रिवृतैव हरन्ति यावती त्रिवृतो मात्राः अग्निर्वै त्रिवृत् यावद्वा अग्नेर्दहतो धूमभुजेत्यानुव्येति तावती त्रिवृतो मात्राः अग्नेरेवैनन्तत् मात्रां सायुज्यगं सलोकदाहं गमयन्ति अथ यत्पञ्चदशेन स्तुवते पञ्चदशेनैव तद्यजमानमाददते तम् पञ्चदशेनैव हरन्ति यावती पञ्चदशस्य मात्राः चन्द्रमा वै पञ्चदशः एष हि पञ्चदश्यामपक्षीयते पञ्चदश्यामापूर्यते चन्द्रमस एवैनन्तत् मात्रां सायुज्यगं सलोकदाहं गमयन्ति अथ यत्सप्तदशेन स्तुवते सप्तदशेनैव तद्यजमानमाददते तगु सप्तदशेनैव हरन्ति यावती सप्तदशस्य मात्राः प्रजापतिर्वै सप्तदशः प्रजापतेरेवैनन्तत् मात्रां सायुज्यगं सलोकदाहं गमयन्ति अथ यदेकविपुंसेन स्तुवते एकविपुंसेनैव तद्यजमानमाददते तमेकविपुंसेनैव हरन्ति यावत्येकविपुंसस्य मात्राः असौ वा आदित्य एकविपुंसः आदित्यस्यैवैनन्तत् मात्रां सायुज्यगं सलोकदाहं गमयन्ति ते कुश्यौः व्यघ्नन् ते अहोरात्रे अभवताम् अहरेव सुवर्णाभवत् यदा रात्रिः स यदादित्य उदेति एतामेव तत्सुवर्णाङ्कुशीमनुसमेति अथ यदस्तमेति एतामेव तद्रजताङ्कुशीमनुसंविशति प्रह्लादो हवैकायाधवः विरोचनज्ञस्वम् पुत्रमुदाहास्यते स प्रधरो भवत् तस्मात् प्रधरादुदकन्नाजामेत् ये वै चत्वारस्तोमाः कृतन्वत् अथ ये पञ्च कलिः सः तस्माच्चतुष्टोमः तच्चतुष्टोमस्य चतुष्टोमत्वम् तदाहुः कथमानि तानि ज्योतिगुंषि यगेतस्य स्तोमादिति त्रिवृत्पञ्चदशः सप्तदश एकविपुंसः एतानि भावतानि ज्योतिगुंषि यगेतस्य स्तोमाः सोऽब्रवीत् सप्तदशेन ह्रियमाणो व्यवेशिषि विरज्यतमेति तमश्विनो धानाभिरभिषज्यता भूषाकरम्भेण भारती परिभापेण मित्रावरुणोपयस्य या तदाहुः यदश्विभ्याः धानाः पूष्णः करम्भः भारत्यै परिभापः मित्रावरुणयोः पयस्याथ
तस्मादेतेषागो हविषामिन्द्रमेव यजन्तीति एताह्येनम् देवता इति ब्रूयात् एतैर्हविर्भिरभिषज्यस्तस्मादिति तम्मस ओष्टाकपालेन प्रातः सवने विषज्यन् रुद्रा एकादशकपालेन माध्यन्दिने सवने विश्वे देवा द्वादशकपालेन तृतीयसवने स यदष्टाकपालान् प्रातः सवने कुर्यात् एकादशकपालान् माध्यन्दिने सवने द्वादशकपालास्तृतीयसवने विलोमतद्यज्ञस्य क्रियेत एकादशकपालानेव प्रातः सवने कुर्यात् एकादशकपालान् माध्यन्दिने सवने एकादशकपालास्तृतीयसवने यज्ञस्य सलोमत्वाय तदाहुः यद्वसूनाम् प्रातः सवनम् रुद्राणाम् माध्यन्दिनकुम् सवनम् विश्वेषाम् देवानाम् तृतीयसवनम् अथ कस्मादेतेषागुम् हविषामिन्द्रमेव यजन्तीति एताह्येनम् देवता इति ब्रूयात् एतैर्हविर्भिरभिषज्यस्तस्मादिति तस्या वाचोपपादादभिभयुः तमेतेषु सप्तसु छन्दस्वश्रयन् यदश्रयन् तच्छ्रायन्ति यस्य श्रायन्ति यत्त्वम् यदवारयन् तद्वारवन्ति यस्य वारवन्ति यत्त्वम् तस्या वाच एवावपादादभिभयुः तस्मा एतानि सप्तचतुरुत्तराणि छन्दागस्युपादधुः तेषामतित्रीण्यरिष्यन्त न त्रीण्युदभवन् स बृहतीमेवास्पृशत् द्वाभ्यामक्षराभ्याम् अहोरात्राभ्यामेव तदाहुः कतमासा देवाक्षरा बृहती यस्याम् तत्प्रत्यतिष्ठत् द्वादशपौर्णमास्याः द्वादशाष्टकाः द्वादशामावास्याः एषा वावसा देवाक्षरा बृहती यस्याम् तत्प्रत्यतिष्ठदिति यानि च छन्दागस्यत्यरिच्यन्त यानि च नोदभवन् तानि निर्वीर्याणि हीनान्यमन्यन्त सा ब्रवीद्बृहती मामेव भूत्वा मामुपसर्ग्यश्रयतेति चतुर्भिरक्षरैरनुष्टुर्बृहतीन्नोदभवत् चतुर्भिरक्षरैः पङ्क्तिर्बृहतीमत्यरिच्यत तस्यामेतानि चत्वार्यक्षराण्यपच्छिद्या दधात् ते बृहती एव भूत्वा बृहतीमुपसमश्रयताम् अष्टाभिरक्षरैरुष्णिबृहतीन्नोदभवत् अष्टाभिरक्षरैस्त्रिष्टुबृहतीमत्यरिच्यत तस्यामेतान्यष्टावक्षराण्यपच्छिद्या दधात् ते बृहती एव भूत्वा बृहतीमुपसमश्रयताम् द्वादशभिरक्षरैर्गायत्री बृहतीन्नोदभवत् द्वादशभिरक्षरैर्जगती बृहतीमत्यरिच्यत तस्यामेतानि द्वादशाक्षराण्यपच्छिद्या दधात् ते बृहती एव भूत्वा बृहतीमुपसमश्रयताम् सोऽब्रवीत् प्रजापतिः छन्दागुम् शिरथो मे भवत युष्माभिरहमेतमध्वानमनुसञ्चराणीति तस्य गायत्री च जगती च पक्षापभवताम् उष्णिक् च तृष्टुप् च प्रष्ट्यौः अनुष्टुप् च पङ्क्तिश्चतुर्यौ बृहत्येवोद्धिरभवत् स एव छन्दो रथमास्थाय एतमध्वानमनुसमचरत् एतगो हवै छन्दो रथमास्थाय एतमध्वानमनुसञ्चरति येनैष एतत्सञ्चरति
यदेवं विद्वान् सोमेन यजते यबुजैनमेवं वेद अनुमत्यै पुरोडाशमष्टाकपालं निर्वपति ये प्रत्यञ्चः संज्ञाया अवशीयन्ते तन्नैर्हृतमेककपालम् इयं वानुविः इयन्निरृतिः नैरृतेन पूर्वेण प्रचरति पाप्मानमेव निर्वृतिं पूर्वान्निरवदयते एककपालो भवति एकदैव निर्वृतिं निरवदयते यदहुत्वागार्हवत्यदीयुः रुद्रो भूत्वाग्निरनोक्थाय अध्वर्यं च यजमानं च हन्यात् वीः स्वाहाहुतिञ्जुषाण इत्याह आहुत्यैवैनगुं शमयति नातिमार्च्छत्यध्वर्यर्न यजमानः एकोल्मुखेन यन्ति तद्धि निर्वृत्यै भागधेयम् इमान् निशयन्ति एषा वै निर्वृत्यै दिक् स्वायामेव दिशि निर्वृतिं निरवदयते सकृत इरिणे जुहोतिप्रतरेवा एतद्वै निर्वृत्या आयतनम् स एवायतने निर्वृतिं निरवदयते एष ते निर्वृते भागयित्याह निर्दिशत्येवैनाः भूते हविष्मत्यसीत्याह भूतिमेवोपावर्तते मुञ्जे मम गुंहस इत्याह अगुंहस एवैनं मुञ्चति अङ्गुष्ठाभ्याञ्जुहोति अन्तत एव निर्वृतिं निरवदयते कृष्णं वास कृष्णदोषं दक्षिणा एतद्वै निर्वृत्यै रूपम् रूपेणैव निर्वृतिं निरवदयते अप्रतीक्षमायन्ति निर्वृत्या अन्तर्हित्यै स्वाहा नमो य इदं चकारेति पुनरेत्यगार्हवत्ये जुहोति आहुत्यैव नमस्यन्तो गार्हवत्यमुपावर्तन्ते आनुमतेन प्रचरति इयं वा अनुमतिः इयमेवास्मै राज्यमनुमन्यते धेनुर्दक्षिणा इमामेव धेनुं कुरुते आदित्यं चरं निर्वपति उभयेष्वेव प्रजा स्वभिषिच्यते दैवीषु च मानुषीषु च वरो दक्षिणा वरो हि राज्यगुं समृद्ध्यै आज्ञा वैष्णवमेकादशकपालं निर्वपति अग्निः सर्वा देवताः विष्णुर्यज्ञः देवताश्चैव यज्ञं चावरुन्धे वामनो मही दक्षिणा यद्वही तेनाग्नेयः यद्वामनः तेन वैष्णवः समृद्ध्यै अग्निशोमीयमेकादशकपालं निर्वपति अग्निशोमाभ्यां वा इन्द्रो वृत्रमहन्निति यदग्निशोमीयमेकादशकपालं निर्वपति वार्तघ्नमेव विजित्यै हिरण्यं दक्षिणा समृद्ध्यै इन्द्रो वृत्रगो हत्वा देवताभिश्चेन्द्रियेण च व्याहार्ध्यत स चेतमैन्द्राग्नमेकादशकपालमपश्यत् तन्निरवपत् तेन वै स देवताश्चेन्द्रियं चावारुन्ध यदैन्द्राग्नमेकादशकपालं निर्वपति देवताश्चैव तेनेन्द्रियं च यजमानो वरुन्धे ऋषभो बहि दक्षिणा यद्वहि तेनाग्नेयः यदृषभः तेनैन्द्रः समृद्ध्यै आग्नेयमष्टाकपालं निर्वपति ऐन्द्रं दधि यदाग्नेयो भवति अग्निर्वै यज्ञमुखम् यज्ञमुखमेवर्धिं पुरस्ताद्धत्ते यदैन्द्रं दधि
इन्द्रियमेवावरुन्धे ऋषभो वही दक्षिणा यद्वही तेनाः धेयः यदृषभः तेनैन्द्रः समृद्ध्यै यावतीर्वै प्रजा ओषधीनामहुता नामास्मिन् ताः परा भवन् आग्रहणम् भवति हुताज्ञाय यजमानस्य पराभावाय देवाः ओषधीष्वादिमयुः ता इन्द्राग्नी उदजयताम् तावेदमैन्द्राग्नन् द्वादशकपालन्निरवृणाताम् यदैन्द्राग्नो भवत्युज्जित्यै द्वादशकपालो भवति द्वादशमासाः संवत्सरः संवत्सरेणैवास्मान्नमवरुन्धे वैश्वदेवश्चरुर्भवति वैश्वदेवं वा अन्नम् अन्नमेवास्मै स्वदयति प्रथमजो वत्सो दक्षिणा समृद्ध्यै हरिः ओम्। Oh